Mahalakshmi and to Sri Rama also during Deepavali. But let's start this evening's program with a salute to Ganesha, presenting Ganesha Pancharatnam. Performing Ganesha Pancharatnam are R.B. Balya, Aditi Gopavalam, Arya Daniel, Charika Palni, Medhavi Satyani, Mitra Prashant, Nishtha Jaisalpura, Sahasra Gule, Tara Abhina, and Vedika Satyani. नमः सुरारिनिर्जनं नदाधिकापदुद्धरं न चेतरादिभीकरं नमोदिताकभास्वरं नमः सुरारिनिर्जनं नदाधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं समाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं तरेतरोदरं वरं करे भवत्रमक्षरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं तरेतरोदरं वरं करे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं अनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमाचरं चिरन्तनोऽपि भाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् अकिञ्चनातिमाचरं चिरन्तनोऽपि भाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं प्रपोलदानवारणं भजे पुराणवारणम् We now present Ramachandraya Mangalam